ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇಂದು ಶುಭಯೋಗದ ಹುಣ್ಣಿಮೆ ಈ ಹುಣ್ಣಿಮೆಯು ಜ್ಯೇಷ್ಠ ಮಾಸದಲ್ಲಿ ಬರುವುದರಿಂದ ಈ ಹುಣ್ಣಿಮೆಯನ್ನು ಜ್ಯೇಷ್ಠ ಹುಣ್ಣಿಮೆ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ ಹಾಗಾಗಿ ಈ ದಿನ ನಾವು ಒಂದು ಶಕ್ತಿಶಾಲಿ ಶ್ರೀಲಕ್ಷ್ಮೀನಾರಾಯಣ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ವಿಶೇಷ ದಿನ ನಾವು ಈ ಮಂತ್ರವನ್ನು ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಹಾಗೂ ಸಾಯಂಕಾಲದಲ್ಲಿ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಘೋರ ಕಷ್ಟಗಳು ಕೂಡ ತಕ್ಷಣ ಪರಿಹಾರವಾಗುತ್ತವೆ ಜೀವನಕ್ಕೆ ಆಧಾರ ಸಿಗುತ್ತದೆ ಪದೇ ಪದೇ ಬರುವ ದುಃಖಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ದೋಷಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಉಬ್ಬಸದ ಸಮಸ್ಯೆ ಇರುವವರು ಈ ಒಂದು ಸರಳ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ನಾಲ್ಕು ತೊಳ ಬೆಳ್ಳುಳ್ಳಿಯನ್ನು ತೆಗೆದುಕೊಂಡು ಅದನ್ನು ಜಜ್ಜಿ ಅದರ ಸಿಪ್ಪೆಯನ್ನು ತೆಗೆಯಿರಿ ನಂತರ ಅದನ್ನು ಒಂದು ಲೋಟ ಹಾಲಿಗೆ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಹದಿನೈದು ನಿಮಿಷಗಳ ಕಾಲ ಬೇಯಿಸಿ ನಂತರ ಈ ಹಾಲನ್ನು ಕುಡಿಯಿರಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಉಬ್ಬಸ ರೋಗ ಉಲ್ಬಣವಾಗುವುದಿಲ್ಲ ಮತ್ತು ಗುಣಮುಖವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರ ಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣಾಯೆಂದು ಕಾಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಆರ್ಥಾನಾಂ ದುಃಖ ಶಮನೆ ದೀಕ್ಷಿತಂ ಪ್ರಭುಮವ್ಯಯಂ ಅಶೇಷ జగದಾಧಾರಂ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣಂ ಭಜೇ आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानाम् दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानाम् दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानाम् दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानाम् दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानाम् दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मी नारायणम् भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष लक्ष्मीनारायणं भजे